अथ एकादशोऽध्यायः। ॐ प्रत आश्विनि पवमानधेनवो दिव्या अस्त्रीग्रन्पयसाधरीमणि प्रान्तरिक्षास्थाविरीस्ते अस्त्रिक्षतये त्वां मृजन्त्रीशीषाणवेधसः उभयतः पवमानस्य रश्मयो ध्वरुवस्य सतः पर्यन्ति केतवः। जदि पवित्रे अधिनुज्यते हरिसत्तानि योनौ कलसे सुसीदति विश्वाधामानि विश्वचक्षरिभव प्रभोष्टे सतः पर्यन्ति केतवः। व्यानशी पवसे सोमधर्मणा पतिर्विश्वस्य भुवनस्य राजसि पवमानो अजीजन दिवश्चित्रं न तन्यतुम् ज्योतिर्वैश्वानरं बृहत पवमानरसस्तव मदो राजन्नदुच्छुनः विवारमव्यमर्षति पवमानस्य ते रसो दक्षो विराजति द्युमान् ज्योतिर्विश्वं सदृशे प्रयद्गावो न भूर्णयस्त्वेषा अयासो अक्रमुः घ्नन्तकृष्णामपत्वचा। सुवितस्य वनामहेति सेतुं दुरायं सायामदस्युमव्रतम् शृण्वे वृष्टिरिव स्वनः पवमानस्य सुस्मिनः चरन्ति विद्युतो दिवि आपवस्वमहीमिषं गोमदिन्दो हिरण्यवत अस्ववत्सोमवीरवत पवस्व विश्वचर्षण आमही रोदसी प्रिणा उषा सूर्यो न रश्मिभिः परिणः शर्मयन्त्या धारया सोम विश्वतः सरारसेव विष्टपम्। आशूरर्ष बृहन्मते परिप्रियेण धाम्ना जत्रा देवा इति ब्रुवन् परिस्कृण्वन्ननिष्कृतं जनाय यातयन्निशः वृष्टिं दिवः परिस्रव। अयं स यो दिवस्परि रघुयामा पवित्र आ सिन्धोरुर्मा व्यक्षरत सुत एति पवित्र आत्रिषिं दधान ओजसा विचक्षाणो विरोचयन् आविवासन्परावतो यथो अर्वावतः सुतः इन्द्राय शिष्यते मधु। समीचीना अनूषत हरिं हिन्वन्त्यद्रिभिः इन्दुमिन्द्राय पीतये हिन्वन्ति सूरमुस्त्रय स्वसारो जायमत्पतिं महामिन्दुं महीयुवः पवमानः रुचा देवदेवेभ्यः सुतः विश्वावसून्याविश आपवमानसुस्तुतिं वृष्टिं देवेभ्यो दुवः ईशे पवस्व संयताम्। जनस्य गोपा अजनिष्ट जागृविरग्निसुदक्षसुविताय नव्यसे ग्रतः प्रतीको बृहता दिवस्पृशाद्युमद्विभाति भरतेभ्यः शुचिः। त्वामग्ने अङ्गिरसो गुहाहितमन्वविन्दं चित्स्रियाणं वने वने स जायसे मध्यमानः सहो महत्त्वामाहुः सहस्पुत्रमङ्गिरः। जगनस्य केतुं प्रथमं पुरोहितमग्निं नरश्रीषधस्ते समिन्धते इन्द्रेण देवैः सरथं सबर्हिषि सीदन्निहोता यजथाय सुक्रतुः। अयं वां मित्रावरुणा सुतः सोमऋतावृथा ममेदिह सुतं हवम्। राजाना वनः विद्रुहाध्वरुवे सदस्युत्तमे। सहस्रस्थूण आशाथे। तासं राजागृता स्तुति आदित्यादानुनस्पति सचेते अनहवभरम्। इन्द्रो दधीचो अस्तिभिर्वित्राण्यप्रतिस्कृतः जघाननवतिर्नव। इच्छन्न स्वस्य यश्चिरः पर्वते स्वपसृतं तद्विदश्चर्यणावती। अत्राह घोरमन्वत नाम त्वष्टुरपीच्यम् इत्था चन्द्रमसो गृहे। इयं वामस्य मन्मन इन्द्रागनी पूर्व्यस्तुतिः अभ्रादृष्टिविराजनी। शृणुतं जरितुर्हवमिन्द्राग्नि वनतं गिरः ईशानापिप्यतं धियः। मा पापत्वाय नो नरेन्द्राग्निमाभिशस्तये मानोरीरततं निधे। पवस्वदक्षसाधनो देवेभ्य पीतये हरे मरुद्भ्यो वायवे मदः। संदेवै शोभते वृषा कविर्यो नावधिप्रियः पवमानो अदाभ्यः। पवमानधियाहितोऽभियोनिं कनिक्रदत धर्मणा वायुमारुहः। तवाहं सोमारारणः इन्दो दिवे दिवे पुरूणि बभ्रूणि चरन्ति मामवपरिधिं रतिताङ्गिः। तवाहं नक्तमुत सोमते दिवा दुहानो बभ्र ऊधनी। गृणातपन्तमतिसूर्यपरशकुना इव पत्नीम्। पुनानो अग्रभीदविविश्वामृधो विचर्षणिः शुम्भन्ति विप्रं धीतिभिः। आयोनिमरुणोरुहद्गमिन्दिन्द्रो वृषासुतं ध्रुवे सदसि सीदतु। नूनो रयिं महामिन्दोऽस्मभ्यं सोम विश्वतः आपवस्व सहस्रिणम्। पिबा सोममिन्द्रमदन्तु त्वया यन्ते सुसावहर्यस्वाद्रिः। सोतुर्बाहुभ्यां सुयतो नार्वा जस्ते मदो युज्यश्चारुरस्ति येन वित्राणि हर्यस्वहंसि। सत्त्वामिन्द्रः प्रभुव सोममत्तो बोधासु मे मघवन्वाच मे मां यान्ते वसिष्ठो अर्चति प्रशस्तिम्। इमा ब्रह्मस्तधमादेजुषस्व दृष्ट्वाप्यतना अभिभूतरं नरस्सजूसतक्षुरिन्द्रं जजनुश्जराजसे। कत्वे वरेस्ते मन्यामूरीमुतोग्रमोजिष्टं तरसं तरस्विनाम्। नेमिं नमन्ति चक्षसा मेषं विप्रा अभिस्वरे सुदीतयो अद्रुहोऽपि कर्णे तरस्विन समक्वभिः। समुरे भासो अस्वरन्निन्द्र सोमस्य पीतये सपतिर्यदि वृधे गतवन्तो योजसा समूतिभिः। जो राजा चर्षणीनां यातारथेभिरिद्रिगुः विश्वासां तरुताप्यतनानां ज्येष्ठं यो वृत्रहा गृणे। इन्द्रं तं शुम्भपुरुन्मन्नवसे यस्य पिता विधर्तरे। हस्तेन वज्रप्रतिधायि दर्शतो महां देवो न सूर्यः। परिप्रियादिवः कविर्वयांसि नप्त्योर्हितः स्वानेर्याति कविक्रतुः। ससूनुर्मातरा शुचिर्जातो जाते अरोचयत महान्महीरिता वृथा। प्रप्रक्षयाय पन्यसे जनाय जुष्टो अद्रुहः वीत्यर्षः पनिष्टये। त्वं याङ्गदेव्यं पवमानः जनिमानि द्युमत्तमः अमृतत्वाय घोषयन्। जेनानवद्वादध्यङ्गपोर्णुते येन विप्रास आपिरे। देवानां सुन्मे अमृतस्य चारुणो येन स्रवांस्याशत। सोमः पुनान ऊर्मिणा व्यंवारं विधावति अग्रे वाचः पवमानः कनिक्रदत। धीभिर्मृजन्ति वाजिनं वने क्रीडन्तमत्यवे अभितिपृष्टं मतयः समस्वरन्। असर्जिकलशाम् अभिमीध्वान् सप्तिर्न वाजयुः पुनानो वाचं जनयन्न शिष्यदत। सोमः पवते जनिता मतीनां जनिता दिवो जनिता पृथिव्याः जनिताग्नेर्जनिता सूर्यस्य जनितेन्द्रस्य जनितोत विष्णोः। ब्रह्मा देवानां पदवी कवीनां ऋषिर्विप्राणां महिषो मृगाणां शेनो गृध्राणां स्वदितिर्वनानां सोमः पवित्रमत्येति रेभन्। प्रावीरिपत्वाश्च ऊर्मिं न सिन्धुर्गिरस्तोमान् पवमानो मनीषाः अन्तपश्यन् व्रजने मावराण्यातिष्ठति वृषभो गोषु जानन्। अग्निं वो वृधन्तमध्वराणां पुरोतमम् अच्छानप्त्रे सहस्वते। अयं यथा न आभुवस्त्वष्टा रूपेव तक्ष्या अस्य गत्वा यशस्वतः। अयं विश्वा अभिश्रियोऽग्निर्देवेषु पत्यते आवाजैरूपनो गमत। इममिन्द्रसुतं पिब ज्येष्ठममर्त्यं मदं शुक्रस्य त्वाव्यक्षरन्धारारितस्य सादने। न किष्टवद्रथीतरो हरी यदिन्द्र यच्छसे न किष्टुवानो मृज्मना न किस्वस्त आनशे। इन्द्राय नूनमर्चतोक्थानि च ब्रवीतन सुता अमत्सुरिन्दवो ज्येष्ठं नमस्यता सहः। इन्द्रजुषस्व प्रवहा याहि शूरहरिः पिबा सुतस्य मतिर्न मदोश्चक्कानश्चारुर्मदाय। इन्द्रजठरं नव्यं न प्रणुस्व मधुर्दिवो न अस्य सुतस्य स्वार्णोपत्वा मदासु वाचो अस्तुः। इन्द्रस्तुराशान्मित्रो न जघान वृत्रं यतिर्न बिभेदबलं भृगूर्न ससाहे शत्रुन्मदे सोमस्य। अथ द्वादशोऽध्यायः। ॐ गोवित्पवस्व वसुविद्विरण्यविद्रेतोधा इन्दो भुवनेश्वर्पितः। तं सुवीरो असि सोम विश्ववित्तं त्वा नर उपगिरेम आसते। त्वं निचक्षसा असि सोम विश्वतः पवमान वृषभता विधावसि। स नः पवस्व वसो मद्विरण्यवद्वयं स्याम भुवनेषु जीवसे। ईशान इमा भुवनानि ईयसे युजान इन्द्रो हरितः सुपर्ण्यः। तास्ते क्षरन्तु मधुमद्धृतं पयस्वव्रते सोम तिष्ठन्तु पृष्टयः। पवमानस्य विश्ववित्प्रति सर्गा अस्रिक्षत सूर्यस्येव न रश्मयः। केतुं कृण्वन्न दिवस्परि विश्वारूपाभ्यर्षसि समुद्रः सोम पिन्वसे। जज्ञानो वाचमिष्यसि पवमान विधर्मणि क्रन्दं देवो न सूर्यः। प्रसोमासो अधन्विषु पवमानास इन्दवः श्रीनाना अप्सु वृञ्जते। अभिगावो अधन्विषुरापो नः प्रवतायतिः। पुनाना इन्द्रमाशत। प्र पवमान धन्वसि सोमेन्द्राय मादनः नृभिर्यतो विनीयसे। इन्दो यदिद्रिभिः सुतः पवित्रं परिदीयसे अरमिन्द्रस्य धाम्ने। त्वं सोम नृमादनः पवस्व चर्षणीधृतिः सस्निर्यो अनुमाद्यः। पवस्व वृत्रहन्तम उक्थेभिरनुमाद्यः शुचिः पावको अद्भुतः। शुचिः पावक उच्यते सोमः सुतः मधुमान् देवा वीरकसंशः। प्रकविर्देवभीतयेभ्या वारेभिरव्यत साभान् विश्वा अभिस्पृधः। सहिष्मा जरितृभ्य आवाजं गोमन्तमिन्वति पवमानः सहस्रिणाम्। परिविश्वानि चेतसा मृज्यसे पवसे मती स नः सोमस्रवो विदः। अभ्यर्ष बृहद्यशो मघवद्भ्ययो ध्रुवं रयिम् ईशं स्तोतृभ्य आभर। त्वं राजेव सुव्रतो गिरः सोमा विवेशिथ पुनानो वह्ने अद्भुत। स वह्निरप्सु दुष्टरो मृज्यमानो गभस्योः सोमश्च मूषु सीदति। क्रीडुर्मखो न मंहयुः पवित्रं सोम गच्छसि ददस्तोत्रे सुवीर्यम्। जवं यवं नो अन्धसा पुष्टं पुष्टं परिस्रव विश्वा च सोम सौभगा। इन्दो यथा तव स्तवो यथा ते जातमन्धसः निबर्हिषि प्रिये सदः। उत नो गोविदस्ववित्पवस्व सोमान्धसा मक्षूतमेभिरहभिः। जोजिनाति न जीयते हन्ति शत्रुमवीत्य सः पवस्व सहस्रजित। जास्ते धारा मधुश्च्युतो शीघ्रमिन्द ऊतये ताभिः पवित्रमासदः। सो अर्षेन्द्राय पीतये तिरो वाराण्यव्यया सीदनृतस्य योनिमा। त्वं सोम परिस्रवस्वादिष्टो अङ्गिरोभ्यः वरिवो विद्रुतं पयः। तव स्त्रियो वरसस्येव विद्युतोऽग्ने चिकित्र उषसामि वेतयः। जदोषधीरभिसृष्टो वनानि च परिस्वयं चिनुषे अन्नमासनी। वातोपजूत ईशितो वशाम् अनुतृषु यदन्नावे विषिद्वितिष्ठसे। आते यतन्ते रथ्यो यथा पृथक् शर्धास्यग्ने अजरस्य दक्षतः। मेधाकारं विदथस्य प्रसाधनमग्निं होतारं परिभूतरं मतिम्। त्वामर्भस्य हविषः समानमित्त्वां महो वृणुते नान्यं तव। पुरुरुणा चिद्वयस्त्वो नूनं वां वरुण मित्रवंशी वां सुमति। तावां सम्यग्दुहाने सस्यामधाम च वयं वां मित्रास्याम। पातं नो मित्रापायुभिरुत त्रायेथां सुत्राता सायामदस्यूतनुभिः। उत्तिष्ठन्नोजसा सह पीत्वा क्षिप्रे अवेपयः सोममिन्द्रश्चमूसुतम्। अनुत्वा रोदसी उभे स्पर्धमाना मदददेताम् इन्द्र यद्यस्युहा भवः। वाचमष्टामदीमहं नवस्रक्तिमृताविधम् इन्द्रात् परितन्वम् अभे इन्द्राग्नि युवामिभेभिस्तोमा अनूषत पिबतं सम्भुवा सुतम् झावां सन्ति पुरुस्पृहो नियुतो दाशुषे नरा इन्द्राग्निताभिरागतम् ताभिरागच्छतं नरोपेदं सवनं सुतम् इन्द्राग्नि सोमपीतये अर्षा सोमाद्युमत्तमोभिः द्रोणानि रोरुवत सीदन्यौ नौ वनेष्वा अप्स्वा इन्द्राय वायवे वरुणाय मरुद्भ्यः सोमा अर्षन्तु विष्णवे ईशं तोकाय नो दधदस्मभ्यं सोम विश्वतः आपवस्व सहस्रिणम् सोम उष्वाणसोतृभिरधिष्णुविभिरवीनाम् अश्वयेव हरिता याति धारया मन्द्रया याति धारया अनूपे गोमान गोभिरक्षा सोमो दुग्धाभिरक्षाः समुद्रं न संवरणान्यग्मन्मन्दी मदाय तोषते जत्सोमचित्रमुख्यं दिव्यं पार्थिवं वसु तन्नः पुनान आभर वृषा पुनान आयुषिं स्तनयन्नधिबर्हिषे हरिः संयोनिमासदः जुवं हिस्तस्वपति इन्द्रश्च सोमगोपति ईशाना पिप्यतं धियः इन्द्रो मदाय वावृते शवसे वित्रहा नृभिः तमेन्महत्स्वाजिषुतिमर्भे हवामहे स वाजेषु प्रणो विशत असि हि वीरसेन्योऽसि भूरिः परादधिः असि दभ्रस्य चिद्वृधो यजमानाय शिक्षति सुन्वते भूरि ते वसु जदुदीरत आजयो धृष्णवे धीयते धनम् जुङ्ष्वामदुश्च्युता हरिः कं हनः कं वसौ दधोऽस्माम् इन्द्रवसौ दधः स्वादोरित्था विषुवतो मधुः पिबन्ति गौर्यः जा इन्द्रेण सयावरीर्वृष्णा मदन्ति शोभता वस्वीरनुस्वराज्यम् ता अस्य प्रशना युवः सोमं श्रीणन्ति पृश्नयः प्रिया इन्द्रस्य धेनवो वज्रं हिन्वन्ति सायकं वस्वीरनुस्वराज्यम् ता अस्य नमसा सहस्तपर्यन्ति प्रचेतसः व्रतान्यस्य सश्चिरे पुरुणे पूर्वचित्तये वस्वीरनुस्वराज्यम् असाव्यं शुर्मदायाप्सु दक्षो गिरिस्थाः श्येनो न योनिमासदत शुभ्रमन्धो देववातमप्सुधौ तं नृभिः सुतं स्वदन्ति गावपयोभिः आदिमश्वं न हेतारमशुशुभन्नमृताय मधुरसं सधमादे अभिद्युम्नं बृहद्यश इसस्पते दीदीहि देवदेवयुं विकोशं मध्यमं युव आवच्यस्व सुदक्षचम्बो सुतो विषां वह्निर्न विश्पतिः वृष्टिं दिवः पवस्वरीतिमपो जिन्वन् गविष्टये धियः प्राणाशिशुर्महीनां हिन्वन्नृतस्य दीधितिं विश्वा परिप्रिया भुवदधद्विता उपकृतस्य पार्श्योरभक्त यद्गुहापदं जगनस्य सप्तधामभिर्यधप्रियम्। त्रीणि त्रितस्य धारया पृष्ठे स्वैरयद्रयीम् मिमिते अस्य योजना विसुक्रतुः। पवस्व वाजसातये पवित्रे धारया सुतः। इन्द्राय सोम विष्णवे देवेभ्यो मधुमत्तरः। त्वां रिहन्ति धीतयो हरिं पवित्रे अद्रुहः। वत्सं जातं न मातरः पवमान विधर्मणि। त्वं द्यां च महिव्रतः पृथिवीं चातिजभृशे। प्रतिद्रापि ममुञ्चथा पवमान महित्वना। इन्दुर्वाजि पवते गोन्योघा इन्द्रे सोमसः इन्वन्मदाय। हन्ति रक्षो बाधते पर्यरातिं वरिवस्कृण्वन् व्रजनस्य राजा। अदधारया मध्वा पृचानस्तिरो रोम पवते अद्रिदुग्धः। इन्दुरिन्द्रस्य सख्यं जुषाणो देवो देवस्य मत्सरो मदाय। अभिव्रतानि पवते पुनानो देवो देवान् स्वेन रसेन पृञ्चन्। इन्दुर्धर्माण्युतुथा वसानो दशक्षिपो अव्यतसानो अव्ये। आते अग्न इधीमहि द्युमन्तं देवाजरं। जद्वस्याते पनीयसी समिद्धि दयति द्यविषं स्तोत्रिभ्य आभर। आते अग्नऋचाः विश्वकरस्य ज्योतिषस्पते। सुश्चन्द्रदश्म विश्वते हव्यवाट्तुभ्यं हूयत ईशं स्तोत्रिभ्य आभर। ओभे सुश्चन्द्र विश्वते दर्वी श्रीणीश आसनी। उतो न उत्पूर्व्या उक्थेषु शवसस्पत ईशं स्तोत्रिभ्य आभर। इन्द्राय सामगायत विप्राय बृहते बृहत। ब्रह्मकृते विपश्चिते पनस्य वे। त्वमिन्द्राभिभूरसि त्वं सूर्यमरोचयः। विश्वकर्मा विश्वदेवां महान् असि। बिभ्राजं ज्योतिषा स्वर्गच्छो रोचनं दिवः। देवास्त इन्द्रसख्याय येमिरे। असावि सोम इन्द्र ते शविष्टदृष्टवागहि। आत्मा प्रणक्तीन्द्रियं रजः सूर्यो न रश्मिभिः। आतिष्ठवित्रहन्द्रसंयुक्ता ते ब्रह्मणा हरि। अर्वाचीनं सुते मनोग्रावा कृणोतु वग्नुना। इन्द्रमेध्वरि वहतो प्रतिदृष्टसवसम्। ऋषीणां सुस्तुतिरुपयज्ञं च मानुषाणाम्। अथ त्रयोदशोऽध्यायः। ॐ ज्योतिर्यज्ञस्य पवते मधुप्रियं पिता देवानां जनिता विभुवसुः। दधाति रत्तं स्वदयोरपेच्यं मदिन्तमो मत्सर इन्द्रियो रसः। अभिक्रन्दन् कलशं वाज्यरसति पतिर्दिवशतधारो विचक्षणः। हरिर्मित्रस्य सदनेषु सीदति मर्मृजानो विभिसिन्धुभिर्वृषा। अग्रे सिन्धूनां पवमानो अर्स्यस्यग्रे वाचो अग्र्यो गोषु गच्छसि। अग्रे वाचस्य भजसे महद्वनं स्वायुतस्तोत्रिभिः सोमसूयसे। अस्रेक्षतः प्रवाजिनो गव्या सोमासो अश्वया शुक्रासो वीरयाशवः। शुम्भमाना ऋतायुभिर्मृज्यमाना गभस्योः पवन्ते वारे अव्यये। ते विश्वादाशुषे वसु सोमा दिव्यानि पार्थिवा पवन्तमानरिक्ष्यान्। पवस्व देववीरति पवित्रं सोमरह्ना इन्द्रमिन्दो वृषाविष। आवच्यस्व महीप्सरो वृषेन्दो द्युम्नवत्तमः आयोनिं धरणसि सदः। अधूक्षतप्रियं मधुधारा सुतस्य वेदसः अपो वसिष्ठसुक्रतुः। महान्तन्त्वा महिरन्त्वापो अर्षन्ति सिन्धवः यज्ञोभिर्वासयिष्यसे। समुद्रो अप्सु मामृजे विष्टम्भो धरुणो दिवः सोमः पवित्रे अस्मयुः। अचिक्रदद्वृषा हरिर्महान्मित्रो न दर्शतः संसूर्येण दित्युते। गिरस्त इन्द ओजसा मर्मृज्यन्ते अपस्युवः जाभिर्मदाय शुम्भसे। तन्त्वा मदाय दृष्टय उलोककृत्तुमीमहे तव प्रशस्तये महे। घोषा इन्दो वृषा अस्य स्वसा वाजया उत आत्मा यज्ञस्य पूर्व्यः। अस्मभ्यमिन्दविन्द्रियं मधोपवस्वधारया पर्जन्यो वृष्टिमान् इव। सना च सोमजेषि च पवमानमहिस्रवः अथानो वस्य संस्कृति। सना ज्योतिः सना सर्विषा च सोमसो भगा अथानो वस्य संस्कृति। सना दक्षमुत क्रतुमप सोममृधो जहि अथानो वस्य संस्कृति। पवितारपुनीतन सोममिन्द्राय पातवे अथानो वस्य संस्कृति। त्वं सूर्येण आभज तव क्रत्वा तवोतिभिः अथानो वस्य संस्कृति। तव क्रत्वा तवोतिभिर्ज्योतिः पश्येम सूर्यम् अथानो वस्य संस्कृति। अभ्यर्षस्वायुधः सोमद्विबर्हसंरयिम् अथानो वस्य संस्कृति। अभ्यार्षानपच्युतो वाजेत्समत्सुषासहि अथानो वस्य संस्कृति। त्वां यज्ञैरविवृधन् पवमानविधर्मणि अथानो वस्य संस्कृति। रयिं नश्चित्रमश्विनमिन्दो विश्वायुमाभर अथानो वस्य संस्कृति। तरत्समन्दिधावति धारासु तस्यान्धसः तरत्समन्दिधावति। उस्रा वेदवसूनामर्तस्य देव्यवसः तरत्समन्दिधावति। भस्रयो पुरुषन्त्योरासहस्राणि दद्महे तरत्समन्दिधावति। आययोर्त्रिंशतं तना सहस्राणि च दद्महे तरत्समन्दिधावति। एते सोमा अस्त्रिक्षत गृणानाशवसे महे मदिन्तमस्य धारया। अभिगव्यानि वीतये नृम्णा पुनानो अर्षसि सनद्वाजः परिस्रव। उत नो गोमतीरिषो विश्वा अर्ष परिष्टुभः गृणाना जमदग्निना। इमं स्तोममर्हते जातवेदसे रथमिव सम्महे मा मनीषया। भद्राहि न प्रमतिरस्य संसद्यग्ने सख्ये मारिषामा वयं तव। भरामेध्मं क्रिणमाना हवीषिन्ते चिन्तयन्तः पर्वणा पर्वणा वयम्। जीवातवे प्रतरां साधया धियोऽग्ने सख्ये मारिषामा वयं तव। शकेम त्वा समिधं साधया धियस्त्वे देवा हविरन्त्याहुतम्। त्वमादित्याम् आवहतान्यूष्मस्यग्ने सख्ये मारिषामा वयं तव। प्रतिवां सूर उदिते मित्रं गृणीषे वरुणम् अर्यमणं रिषादसम्। राया हिरण्यया मतिरीयमवृकाय शवसे इयं विप्रा मेधसातये। ते श्यामदेव वरुणते मित्रसुरभिः सह ईशं सश्च धीमहि। भिन्दि विश्वा अपद्विष परिबाधो जहि मृतः वसुस्पारं तदा भर। जस्य ते विश्वमानुषद्भूरेर्दत्तस्य वेदथि वसुस्पारं तदा भर। जद्वीडाविन्द्रजस्थिरे यत्पर्शाने पराभृतं वसुस्पारं तदा भर। यज्ञस्य हिस्तऋत्विजा सस्नि वाजी सुकर्मसु इन्द्राग्नि तस्य बोधताम्। तोषा सारथयावाना वित्रहणा पराजिता इन्द्राग्नि तस्य बोधताम्। इदं वां मदिरं मद्वदुक्षन्द्रिभिर्नरः इन्द्राग्नि तस्य बोधताम्। इन्द्रायेन्दो मरुत्पते पवस्व मधुमत्तमः अर्कस्य योनिमासदम्। तन्त्वा विप्रा वचोविद परिवस्कृण्वन्ति धर्णसीं संवामृज्यन्त्यायवः। रसन्ते मित्रो अर्यमा पिबन्तु वरुणः कवे पवमानस्य मरुतः। मृज्यमानः सुहस्त्या समुद्रे वाचमिन्वसि रयिं पिशङ्गं बहुलं पुरुस्पृहं पवमानाभ्यर्षसि। पुनानो वारे पवमानो अव्यये वृषे अचिक्रदध्वने। देवानां सोमपवमाननिष्कृतं गोभिरञ्जानो अर्षसि। एतमुद्यं दशक्षिपो मृजन्ति सिन्धुमातरं समादित्येभिरक्षत। समिन्द्रेणोत वायुना सुत एति पवित्र आ संसूर्यस्य रश्मिभिः। स नो भगाय वायवे पूष्णे पवस्त मधुमान् चारुर्मित्रे वरुणे च। रेवतीर्णस्तधमाद इन्द्रे सन्तु तु विवाजाः क्षुमन्तो याभिर्मदेम। आगत्वा वान्त्मनायुक्तस्तोतृभ्यो दृष्टवीयानः ऋणो रक्षं न चक्रयोः। आयद्दुवशतक्रतवा कामं जरित्रिणां ऋणो रक्षं न सचिभिः। सुरूपक्रतुमूतये सुदुघामिव गोदुहे जुहुमसिद्य विद्यवे। उपनस्तवना गहि सोमस्य सोमपापिब गोदा इद्रेवतो मदः। अथा ते अन्तमानां विद्यां सुमतीनां मानो अथिक्य आगहि। उभे यदिन्द्ररोदसी आपप्राथोषा इव महान्तं त्वा महीनां सम्राजं चर्षणीनां। देवी जनित्रजीजनद्भद्रा जनित्रजीजनत। दीर्घं यङ्कुशं यथा शक्तिं बिभर्षि मन्तुं महा। पूर्वेण मघवन्पदावयामजो यथा यमः। देवी जनित्रजीजनद्भद्रा जनित्रजीजनत। अवस्मदुर्हणायतो मर्तस्य तनुहि स्थिरम्। अधस्पदं तमिं क्रुधि यो अस्मान् अभिदासति। देवी जनित्रजीजनद्भद्रा जनित्रजीजनत। परिस्वानो गिरिष्ठाः पवित्रे सोमो अक्षरत। मदेषु सर्वथा असि। त्वं विप्रस्त्वं कविर्मधुप्रजातमन्दसः। मदेषु सर्वथा असि। त्वे विश्वे सजोषसो देवासपीतिमाशत। मदेषु सर्वथा असि। स सुन्वेयो वसूनां यो रायामानेताय इडानां सोमो यसुक्षितीनां। जस्यत इन्द्र पिबाद्यस्य मरुतो यस्य वार्यमणा भगः। आयेन मित्रावरुणा करामह इन्द्रमवसे महे। तं वः सखायो मदाय पुना नभपि गायत। शिशुं न हव्ये स्वदयन्त गूर्तिभिः। संवत्स इव मातृभिरिन्दुहिन्वानो अज्यते। देवा वीमदोमतिभिः परिष्कृतः। अयं दक्षाय साधनोऽयं शरदाय वीतये। अयं देवेभ्यो मधुमत्तरः सुतः। सोमा पवन्त इन्दवोऽस्मभ्यं गातुवित्तमाः। मित्रास्वाना अरेपसस्वाद्यस्वर्विदः। ते पूतासो विपश्चित सोमासो दद्याशिरः। सूराणो न दर्शतासो जिगत्नवो ध्रुवाघृते। शुष्वाणासो व्यद्रिभिश्चित्तानां गोरधित्वचि। ईशमस्मभ्यमभितः समस्वरन् वसुविदः। अयापवापवस्वेना वसूनि मां चत्व इन्दो सरसि प्रधन्व। बध्नश्चित्तस्य वातो न जूतिं पुरुमेधा चित्तः कवे नरं धात्। उत न एताः पवया पवस्वादिश्रुते स्रवा यस्य तीर्थे। षष्टिं सहस्रानेगुतो वसूनि वृक्षं न पक्वं धूनभद्रणाय। महीमे अस्य वृषनामशूषे माञ्छत्वे वा प्रशने वा वधत्रे। अस्वापयन्निगुतश्रेहयश्चापामित्राम् अपाचितो अचेतः। अग्ने त्वं नो अन्तम उत त्राता शिवो भुवो वरुध्यः। वसुरग्निर्वसुस्रवा अच्छानक्षीद्युमत्तमोरैन्दाः। तन्त्वा सोचिष्टदिवसुम्नाय नूनमीमहे सखिभ्यः। इमानुकं भुवनासीषधेमेन्द्रश्च विश्वे च देवाः। जज्ञं च नस्तन्वं च प्रजां चादित्यैरिन्द्र सह शीर्षधातु। आदित्यैरिन्द्रसगणो मरुद्भिरस्मभ्यं भेषजाकरत। प्रवोर्छोप प्रव इन्द्राय वित्रहन्तमाय विप्राय गाथं जायत यं जुजोषते। अर्कन्त्यर्कमरुतः स्वर्का आस्तोबति श्रुतो युवास इन्द्रः। उपप्रक्षे मधुमती क्षियन्तः पुष्येम रयिं धीमहेत इन्द्र। अथ चतुर्दशोऽध्यायः। ॐ प्रकाव्यमुशनैव ब्रुवाणो देवो देवानां जनिमा विवक्ति। महिव्रतः शुचिबन्धुपावकः पदावराहो अभ्येतिरेभन्। प्रहंसा सस्त्रिपलावग्नुमच्छामादस्त्वं वृषगणा अयासुः। अङ्गोषिणं पवमानं सखायो दुर्मर्षणं वाणं प्रवदन्ति साकम्। स योजत उरुगायस्य ज्योतिं वृथा क्रीडन्तं मिमितेन गावः। परीणसं कृणुते तिग्मशृङ्गो दिवा हरे ददृशे नक्तमिज्रः। प्रस्वानासो रथा इवार्वन्तो न स्रवस्यवः। सोमासो राये अक्रमुः। हिन्वानासो रथा इव दधन्विरे गवस्योः। भरासकारिणामिव राजानो न प्रशस्तिभिः सोमासो गोभिरञ्जते। जज्ञो न सप्तधातृभिः। परिस्वानास इन्दवो मदाय बर्हणा गिरा। मधो अर्षन्ति धारया। आपानासो विवस्वतो जिन्वन्त उषसो भगम्। सूरा अण्वं वितन्वते। अपद्वारामतीनां वृत्तार्ण्वन्ति कारवः। वृष्णो हरस आयवः। समीचीनास आशत होतार सप्तजानयः। पदमेकस्य पिप्रतः। नाभा नाभिं न आददे चक्षुषा सूर्यं दृशे। कवेरपद्यमादुहे। अभिप्रियं दिवास्पदमध्वर्यूर्भिर्गुहाहितं। शूर पश्यति चक्षसा। असरिक्रमिन्दवपथा धर्मनृतस्य सुश्रियः। विदाना अस्य योजना। प्रधारा मधो अग्र्यो महीरकोऽपि काहते। हरिर्हविषुवन्द्यः। प्रयुजा वाचो अग्र्यो वृषो अचिक्रदध्वने। सद्माभिसत्यो अध्वरः। पर्यत्काव्या कविर्नम्ना पुनानो अर्षति। सर्वाजी सिसासति। पवमानो अभिस्पृधो विशो राजेव सीदति। जदि मृण्वन्ति वेधसः। अव्यावारे परिप्रियो हरिर्वनेषु सीदति। रेभो वनुष्यते मति। स वायोमिन्द्रमश्विना साकं मदेन गच्छति। रणायो अस्य धर्मणा। आमित्रे वरुणे भगे मधोपवन्त ऊर्मयः। विदाना अस्य शक्मभिः। अस्मभ्यं रोदसी रयिं मध्वो वाजस्य सातये। स्रवो वसूनी सञ्जिता। आते दक्षं मयो भुवं वह्निमद्या वृणीमहे। पान्तमा पुरुस्पृहाम्। आमन्द्रमा वरेण्यमा विप्रमा मनीषिणा। पान्तमा पुरुस्पृहम्। आरयिमा सुचेतुनमा सुक्रतो तनुष्वा। पान्तमा पुरुस्पृहम्। मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्ने। कविं सम्राजमतिथिं जनानामासन्नपात्रं जनयन्त देवाः। त्वां विश्वे अमृतजायमानं शिशुं न देवा अभिसंनवन्ते। तव क्रतुभिरमृतत्वमायं वैश्वानर यत्पितरो रदीदेः। नाभिं जज्ञानां सदनं रयीणां महामाहावमपि संनवन्त। वैश्वानरं रथ्यमध्वराणां यज्ञस्य केतुं जनयन्त देवाः। प्रभु मित्राय गायत वरुणाय विपागिरा। महिक्षत्रावृतं बृहत्। सम्राजायागतयोनिमित्रश्चोभा वरुणश्च देवा देवेषु प्रशस्ता। तान् शक्तं पार्थिवस्य महोरायो दिव्यस्य महीपां क्षत्रं देवेषु। इन्द्रायाहि चित्रभानो सुता इमे त्वायवः अन्विभिस्तना पूतासः। इन्द्रायाहि दियेषितो विप्रजूतः सुतावतः उपब्रह्माणि बाघतः। इन्द्रायाहि तुतुजान उपब्रह्माणि हरिवः सुते दधिष्वनश्चनः। तमीरिष्वयो अर्चिषावना विश्वा परिस्वजत कृष्णा कृणोति जिह्वया। जयित्व आविवासति सुम्मन्नमिन्द्रस्य मर्त्या शुम्नाय सुतराम् अपः। तानो वाजवती दिश आशुं पिपृतमर्वतः इन्द्रमग्निं च वोढवे। प्रो अयासीदिन्दुरिन्द्रस्य निष्कृतं सखा सख्युर्न प्रमिदाति सङ्गिराम्। मर्य इव युवतिभिः समर्षति सोमकलशेषतयामनापथा। प्रबोधियो मन्द्रयुवो विपन्युवः पनस्युव संवरणेष्वक्रमुः। हरिं क्रीडन्तमभ्यनूषतस्तुभो बीधेनवपयसे दशिश्रयुः। आन सोमसंयतं पिप्युषीमिषमिन्दोपवस्तपवमान उर्मिणा। जानो दोहते तिरहंसश्चुषे क्षुमद्वाजवन्मधुमत्सुवीर्यम्। न किष्टं कर्मणा न सद्यश्चकारः सदा वृधम्। इन्द्रं न यज्ञैर्विश्वगूर्तं नृभ्यः समदृष्टदृष्टमोजसा। अषाढमुग्रं पृतनासु सासहिं यस्मिन्महीरुरुज्रयः। संधेन वो जायमाने अनो न वृद्ध्यावक्षामीरनो नवुः। सखाय आनिषीदत पुनानाय प्रगायत शिशुं न यज्ञैः परिभूषत स्त्रिये। सभिवत्सं न मातृभिः सृजताकयसाधनम्। देवाव्यं मदमभिद्विषवसं पूतानादक्षसाधनं यथा श्रद्धाय वीतये। यथा मित्राय वरुणाय शन्तमम्। प्रवाजक्षा सहस्रधारस्तिरः पवित्रं विवारमव्ययम्। स वाजक्षा सहस्ररेता अद्भिर्मृजानो गोभिः श्रीणानः। प्रसोमो याहीन्द्रस्य कुक्षा निर्भिर्ये मानो अद्रिभिः सुतः। जे सोमासः परावति ये अर्वावति सुन्विरे जे वादशर्यणावति। ज आजिर्केषु कृत्वसु ये मध्ये पत्स्याना जे वा जनेषु पञ्चसु। तेनो वृष्टिं दिवस्परि पवन्तामासु वीर्यं स्वाना देवास इन्दवः। आते वत्सो मनो यमत्परमात्यस्सधस्तात्। अग्ने त्वां कामये गिरा पुरुत्रा हि सङ्गसि दिशो विश्वा अनुप्रभुः। समस्तु त्वा हवामहे समस्त्वग्निमवसे वाजयन्तो हवामहे वाजेषु चित्रराधसम्। तं न इन्द्राभर ओजो नृम्णं शतक्रतो विचर्षणे आवीरं प्रतनासहम्। त्वं हि नः पिता वसो त्वं माता शतक्रतो बभूविथ। अथा ते सुम्नमीमहे त्वां शुष्मिन् पुरुहूत वाजयन्तमुपब्रुवे सहस्कृत स नो रास्वस्तु वीर्याम्। जदिन्द्रचित्रम इह नास्ति त्वादावृणीमहे। तमद्रिवः। राधस्तन्नो विदध्वस उभया हन्त्याभर। जन्मन्यसे वरेण्यमिन्द्रद्युक्षं तदाभर। विद्यामतस्य ते वयमकूपारस्य दावनः। जत्ते दिक्षु प्रराध्यं मनो अस्ति स्तुतं बृहत्। तेन दृढाचिदद्रिव आवाजं दर्शि सातये। अथ पञ्चदशोऽध्यायः। ॐ शिशुं जज्ञानं हर्यतं मृजन्ति शुम्भन्ति विप्रं मरुतो गणेन। कविर्गिर्भिः काव्येन कविसत्सोमः पवित्रमत्तीति रेभन्। ऋषिमनाय ऋषिकृत्वर्षा सहस्रनीतः पदविः कवीनाम्। तृतीयं धाम महिषस्य साथं सोमो विराजमनुराजतिष्ठुप। चमूथच्छेन शकुनो बिभृत्वा गोविन्दुद्रप्स आयुधानि बिभ्रत। अपामूर्मिः सचमानः समुद्रं तुरीयं धाम महिषो विवक्ति। एते सोमा अभिप्रियमिन्द्रस्य काममक्षरन् वर्धन्तो अस्य वीर्यम्। पुनानासश्च मुषदो गच्छन्तो वायुमश्विना तेनो धत्त सुवीर्यम्। इन्द्रस्य सोमराधसे पुनानो हार्दिचोदय देवानां योनिमासदम्। मृजन्ति त्वादसक्षिपो हिन्वन्ति सप्तधीतयः अनुविप्रा अमादिषुः। देवेभ्यस्वा मदायकं सृजानमतिमेष्यः सं गोभिर्वासयामसि। पुनानः कलशेष्वा वस्त्राण्यरुषो हरिः परिगव्यान्यव्यत। मघो न आपवस्वनो जहि विश्वा अपद्विषः इन्दो सखाय माविश। निचक्षसं त्वा वयमिन्द्रपीतं स्वर्विदं बक्षीमहि प्रजामिषम्। वृष्टिं दिवः परिस्रवद्युम्नं पृथिव्या अधि सहो नः सोमप्रस्तुगाः। सोमः पुनानो अर्षति सहस्रधारो अत्यविः वायोरिन्द्रस्य निष्कृता। पवमानामवस्य वो विप्रमभिप्रगायत शुष्पाणं देववीतये। पवन्ते वाजसातये सोमा सहस्रपाजसः गृणाना देववीतये। उत नो वाजसातये पवस्व बृहतीरिषः द्युमदिन्दो सुवीर्याम्। अत्याहियाना न हेतृभिरस्त्रिक्रं वाजसातये विवारमव्यमाशवः। तेन सहस्रिणं रयिं पवन्तामासु वीर्यां स्वाना देवास इन्दवः। वास्त्रा अर्षन्तीन्दवोऽभिवत्सं न मातरः दधन्विरे गवत्स्योः। जुष्ट इन्द्राय मत्सरः पवमानः कनिक्रदत। विश्वा अपद्विषो जहि अपघ्नन्तो अराम्णः पवमाना स्वर्दृशः झोनावृतस्य सीदत। सोमा असरिग्रमिन्दवः सुतारितस्य धारया इन्द्राय मधुमत्तमाः। अभिविप्रा अनूषत गावो वत्सं न धेनवः इन्द्रं सोमस्य पीतये। मधुर्चुक्षेति साधने सिन्धोरुर्मा विपश्चिता सोमो गौरी अधिस्थितः। दिवो नाभा विचक्षणो व्यावारे महीयते। सोमो यः सुक्रतुः कविः। यः सोमकलशेष्वा अन्तपवित्र आहितः तमिन्दुः परिषस्वजे। प्रवाचमिन्दुरिष्यति समुद्रस्याधिविष्टपि जिन्वकोशं मधुश्च्युता। नित्यस्तोत्रो वनस्पतिर्धेनामन्तसबर्दुघां हिन्वानो मानुषायुजा। आपवमानधारया रयिं सहस्रवर्चसाम् अस्मे इन्दो स्वाभुवाम्। अभिप्रिया दिवः कविर्विप्रस्सधारया सुतः सोमो हिन्वे परावती। उत्ते सुस्मास ईरते सिन्धुरुर्मेरिवस्वनः वाणस्य चोदया पवी। प्रसवेत उदीरते तिस्रो वाचो मखस्युवः यदव्य एषि सानवी। अव्यावारे परिप्रियं हरिं हिन्वन्त्यद्रिभिः पवमानं मधुश्च्युता। आपवस्वमदिन्तमपवित्रं धारया कवे अर्कस्य योनिमा सदा। सः पवस्वमदिन्तमगोभिरञ्जानो अक्तुभिः ऐन्द्रस्य जठरं विश। अया भीति परिस्रव यस्त इन्दो मदेष्वा अवाहन्नवतीर्णव। पुरः सद्य इत्थाधिये दिवो दासाय शम्बरम् अधत्यन्तुर्वशं यदो। परिणो अश्वमश्वविद्गोमदिन्दो हिरण्यवत क्षरा सहस्रिणीरिषः। अपघ्नन् पवते मृधूपसोमो अरावणः गच्छन्निन्द्रस्य निष्कृता। महो नो राय आभर पवमान जहिमृतः रास्वेन्दो वीरवद्यशः। नत्वा शतं च नरुतो राधोदित्सन्तमामिनन् यत्पुनानो मखस्यसे। अयापवस्वधारया यया सूर्यमरोचयः हिन्वानो मानुषीरपः। अयुक्तसूर एतशं पवमानो मनावधि अन्तरिक्षेण यातवे। उतत्या हरितो रथे सूरो अयुक्त यातवे इन्दुरिन्द्र इति ब्रुवन्। अग्निं वो देवमग्निभिस्तजोषा यजिष्ठं दूतमध्वरे कृणुध्वं। जो मर्तेषु निद्रुविरता वा तपुर्मूर्धाघृतान्न पावकः। प्रोथदश्वो न यवसे विश्यन् यदा महः संवरणाद्वयस्थात् आदस्य वातो अनुवाति सोचिरदस्मते व्रजनं कृष्णमस्ति। उद्यस्य ते नवजातस्य वृष्णोऽग्ने चरन्त्यजरा इधानाः। अच्छाद्या मरुषो धूम एषि संदूतो अग्न ईयसे हि देवान्। तमिन्द्रं वाजयामसि महे वृत्राय हन्तवे सवृषा वृषभो भुवत। इन्द्रः सदामने कत ओजिष्ट सबले हितः द्युम्नी श्लोकी सौम्यः। गिरा वज्रो न संभृतसबलो अनपच्युता ववक्ष उग्रो अस्तृतः। अध्वर्यो अद्रिभिस्तुतं सोमः पवित्रम् आनय पुनाहीन्द्राय पातवे। तवत्य इन्दो अन्धसो देवा मधुर्व्याशत पवमानस्य मरुतः। दिवः पीयूषमुत्तमं सोममिन्द्राय वज्रिणे सुनूता मधुमत्तमा। धर्ता दिवः पवते कृत्यो रसो दक्षो देवानामनुमाद्यो नृभिः। हरिसृजानो अत्यो न सत्त्वभिर्वृथा पाजांसि कृणुषे नदीष्वा। पुरो न धत्त आयुधा गवत्स्योऽस्वासिषासन्रथिरो गविष्टिषु। इन्द्रस्य सुस्मद्मीरयन्नपस्यूभिरिन्दुर्हिन्वानो अज्यते मनीषिभिः। इन्द्रस्य सोमपवमान उर्मिणा तवस्यमानो जठरेष्वाविश। प्रणः पिन्व विद्युदभ्रेव रोदसी धियानो वाजा उपमाहि शश्वतः। जदिन्द्रप्रागपागुदङ्यग्बाहूयसे नृभिः। सीमाः पुरोनुषूतो अस्यानवेसि प्रशर्धतुर्वशे। जद्वारुमे रुषमे श्यावके कृप इन्द्रमादयसे सचा। कण्वा सत्त्वा स्तोमेभिर्ब्रह्मवाहस इन्द्रायच्छन्त्यागहि। उभयं शृण्वच्च न इन्द्रो अर्वागिदं वचः। सत्राच्या मघवान् सोमपीतये धिया सविष्ट आगमत। तं हि स्वराजं वृषभं तमोजसा धिषणे निष्टतक्षतुः। उतोपमानां प्रथमो नसीदसि सोमकामं हि ते मनः। पवस्वदेव आयुषगिन्द्रं गच्छतु ते मदः। वायुमारोहधर्मणा पवमान नितोषमेरयिं सोमस्रवायम्। इन्द्रो समुद्रमाविश अपग्दन् पवसे मृधः क्रतुर्वित्सोममत्सरः। नुदस्वादेवयुं जना अभिनो वाजसातमं रयिमर्षशतस्पृहम्। इन्दो सहस्रभरणसन्तु विदुम्निं विभासः। वयन्ते अस्य राधसो वसोर्वसो पुरुस्पृहः। निनेदिष्टतमा इषस्याम सुन्नेते अद्रिगो। परस्य स्वानो अक्षरदिन्दुरव्ये मदच्युतः। धाराय उर्वो अध्वरे ब्राजानयाति गव्ययुः। पवस्व सोममहान् समुद्रः पिता देवानां विश्वाभिधाम। शुक्रः पवस्व देवेभ्य सोमदिवे पृथिव्ये सञ्च प्रजाभ्यः। दिवो धर्तासि शुक्रः पीयूष सत्ये विधर्मन् वाजी पवस्व। प्रेष्ठं वो अतिथिं स्तुषे मित्रमिव प्रियाम्। अग्ने रथं न वेद्याम् कविमिव प्रशंस्यं यं देवास इति द्विता। निमर्त्येष्वादधुः। त्वं यविष्टदासुसो नृं पाहि शृणुहि गिरः। रक्षातोकमुतत्मना। इन्द्रनो गधिप्रियसत्रायिदगूह्य। गिरिर्न विश्वतः पृथुपतिर्दिवः। अभिहि सत्यसोमपा उभे बभूत रोदसी। इन्द्रासि सुन्वतो वृतः पतिर्दिवः। त्वं हि शश्वतीनामिन्द्रधर्ता पुरामसि। हन्तादस्योर्मनो वृधः पतिर्दिवः। पुरां भिन्दुर्युवा कविरमितोजा अजायत। इन्द्रो विश्वस्य कर्मणो धर्ता वज्री पुरुष्टुतः। त्वं बलस्य गोमतो पावरदिन्द्रो बिलम्। त्वां देवा अभिव्युषि सस्तुज्यमानास आविशुः। इन्द्रमीशानमोजसाभिस्तोमेरनुषत। सहस्रं यस्य रातय उत वा सन्ति भूयसी।